वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वरदरं विष्णुं द्विजवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यशोत्रदत्ताक्षपारिसज्जापरिष्यितं विघ्नं निघ्नं च ददतं विश्वक्षेणं समाक्षये गोविन्द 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 अद्य श्रीभगवतो महापुरुषस्य आद्य ब्रह्मणा विजयप्राप्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः अश्विन्नवर्तमाने व्यवहारके चान्द्रमानेन प्रभवादि सत्यसंवत्सराणां मध्ये श्री क्रोधीनाम संवत्सरे दक्षिणायने हेमन्तऋतु मार्गशिरमासे कृष्णपक्षे सप्तम्यायां वासरः वासरस्तु भानुवासरस्तायां शुभनक्षत्र उपानक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायां यस्यां शुभतिथौ श्रीभगवदाज्ञाया भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थं श्री भोगश्रीनिवास समेत श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः राजराष्ट्र अभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेमश्रैरवीरविजयारोग्य अर्थ ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विलबलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थं मनोवाञ्छता फलपूर्णफलसिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः प्रातःकाल कल्याणोत्सवाङ्ग आचार्यमुखेन कारयिष्ये।
पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतुगुम्रनु पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु पातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञियेमा पुनीतां बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसं सर्पगं सपूतमश्न्याति सदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्धयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्रुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्ष्य यमो राजा अप्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। पुरुषमात्रेणेति पुरुषमात्रेण वीति विमीते यज्ञेन वै पुरुषः सम्मित इति सम्मितः यज्ञपरुषेति यज्ञपरुष एव एनं वीति मिमीते यावान् पुरुषः ऊर्ध्वबाहुरित्यूर्ध्वा बाहुः तावान् भवति एतावत् वै पुरुषे वीर्यं वीर्येण एव एनं वीति मिमीते पक्षी भवति नहि अपक्षः पतितुम् अर्हति अरत्निना अक्षौ द्राघीयागुंसौ भवतः तस्मात् पक्षप्रवयागुंसीति पक्षप्रवयागुंसि वयागुंसि याममात्रा वितिव्याममात्रौ पक्षौ च उच्छं च भवति एतावत् वै पुरुषे वीर्यम् वीर्यसम्मित इति वीर्य सम्मितः वेणुना वीति मिमीते आग्नेयः वै वेणुः सयोनित्वायेति सयोनित्वाय यजुषा युनक्ति यजुषा कृशति व्यावृत्या इति वि आवृत्यै षड्गवेनेति षट्गवेन कृशति षट् वै ऋतवः ऋतुभिरित्यऋतुभिः एव एनं कृशति यत् द्वादशगवेनेति द्वादशगवेन संवत्सरेणेति संवत्सरेण एव इयं वै अग्नेः अतिदाहादित्यतिदाहात् अबिभेत् सा एतत् द्विगुणमिति द्विगुणम् अपश्यत् कृष्टं च अकृष्टं च ततः वै इमां न अतीति अदहत् यत् कृष्टं च अकृष्टं च भवति अस्याः अनतिदाहायेत्यनतिदाहाय द्विगुणमिति द्विगुणं तु वै अग्निम् उद्यन्तुमित्युत् यन्तुम् अर्हति इति आहुः यत् कृष्टं च अकृष्टं च भवति अग्नेः उद्यत्या इत्युत् यत्यै एतावन्तः वै पशवः द्विपाद इति द्विपादः च चतुष्पाद इति चतुः पादः च तान् यत् प्राचः उत्सृजेदित्युत् सृजेत्
रुद्राय अपीति दध्यात् यत् दक्षिणा पितृभ्य इति पितृभ्यः नीति धुवेत् यत् प्रतीचः दक्षागुंसि हन्युः उदीचः उदिति सृजति एषा वै देवमनुष्याणामिति देवमनुष्याणां शान्ताधिक् ताम् एव एनान् अनु उदिति सृजति अथो इति खलु इमां दिशम् उदिति सृजति असौ वै आदित्यः प्राण इति प्राणः प्राणमिति प्राणम् एव एनान् अनु उदिति सृजति दक्षिणा पर्यावर्तन्त इति पर्यावर्तन्ते स्वम् एव वीर्यम् अन्विति पर्यावर्तन्त इति पर्यावर्तन्ते तस्मात् दक्षिणः अर्धः आत्मनः वीर्यावत्तर इति वीर्यावत्तरः अथो इति आदित्यस्य एव आवृतमित्या आवृतम् अन्विति पर्यावर्तन्त इति पर्यावर्तन्ते तस्मात् परा अंचः पशवः इति तिष्ठन्ते प्रत्यञ्चः एति वर्तन्ते तिस्रस्तिस्र इति तिस्रः तिस्रः सीताः कृषति त्रिवृतमिति त्रिवृतम् एव यज्ञमुख इति यज्ञमुखे पीति यातयति ओषधीः वपति ब्रह्मणा अन्नम् अवेति रुन्धे अर्के अर्कः चीयते चतुर्दशभिरिति चतुर्दशभिः वपति सप्तग्राम्याः ओषधयः सप्त आरण्याः उभयीषाम् अवरुद्ध्य इत्यवरुद्ध्यै अन्नस्यान्नस्येत्यन्नस्य अन्नस्य वपति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अवरुद्ध्य इत्यवरुद्ध्यै कृष्टे वपति कृष्टे हि ओषधयः प्रतितिष्ठन्तीति प्रतितिष्ठन्ति अनुसीतमित्यनुसीतं वपति प्रजात्य इति प्रजात्यै द्वादशस्विति द्वादशसु सीतासु वपति द्वादश मासाः संवत्सर इति संवत्सरः संवत्सरेणेति संवत्सरेण एव अस्मै अन्नं पचति यत् अग्निचिदित्यग्निचित् अनवरुद्धस्येत्यनवरुद्धस्य अश्नीयात् अवरुद्धेनेत्यवरुद्धेन वीति रुध्येत ये वनस्पतीनां फलग्रहय इति फलग्रहयः तान् इद्मे अपि प्रेति उक्षेत् अनवरुद्धस्येत्यनवरुद्धस्य अवरुद्ध्य इत्यवरुद्ध्यै दिग्भ्य इति दिग्भ्यः लोष्टान् समिति अस्यति दिशाम् एव वीर्यम् अवरुध्येत्यवरुध्य दिशां वीर्ये अग्निं छिनुते यं विश्यात् यत्र सः स्यात् तस्यै दिशः लोष्टम् एति हरेत् इशम् ऊर्जम् अहम् इतः एति ददे इति इशम् एव ऊर्जम् तस्यै दिशः अवेति रुन्धे क्षोधुकः भवति यः तस्यां दिशि भवति उत्तरवेदिमित्युत्तरवेदिम् उपेति वपति उत्तरवेद्यामित्युत्तरवेद्यां हि अग्निः क्षीयते अथो इति पशवः वै उत्तरवेदिरित्युत्तरवेदिः पशून् एव अवेति रुन्धे अथो इति यज्ञपरुष इति यज्ञपरुषः अनन्तरित्या इत्यनन्तः इत्यै अग्ने तव श्रवः वयः इति सिकताः नीति वपति एतत् वै अग्नेः वैश्वानरस्य सूक्तमिति सुउक्तम् सूक्तेनेति सुउक्तेन एव वैश्वानरम् अवेति रुन्धे षट्भिरिति षट्भिः नीति वपति षट् वै ऋतवः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः अग्निः वैश्वानरः साक्षादिति साक्षात् एव वैश्वानरम् अवेति रुन्धे समुद्रं वै नाम एतत् छन्दः समुद्रम् अन्विति प्रजा इति प्राजाः प्रेति जायन्ते यत् एतेनासिकताः निवपतीति निवपति प्रजानामिति प्राजानां प्रजननायेति प्रजननाय इन्द्रः वृत्राय वज्रं प्रेति अहरत् सः त्रेधा वीति अभवत् स्फ्यः तृतीयम् ततः तृतीयं यूपः तृतीयं ये अन्तःशरा इत्यन्तः शराः अशीर्यन्ताथाः शर्कराः अभवन् तत् शर्कराणां शर्करत्वमिति शर्करत्वं
वज्रः वै शर्कराः पशुः अग्निः यत् शर्कराभिः अग्निं मिनोतीति परिमिनोति वज्रेण एव अस्मै पशून् परीति गृह्णाति तस्मात् वज्रेण पशवः परिगृहीता इति परिगृहीताः तस्मात् स्थेयान् अस्थेजसः न उपेति हरते त्रिसप्ताभिरिति त्रिसप्ताभिः पशुकामस्येति पशुकामस्य मिनुयात् सप्ता वै दशन्याः प्राणा इति प्राणाः पशवः प्राणैरिति प्राणैः एव अस्मै पशून् अवेति रुन्धे त्रिनवाभिरिति त्रि भ्रातृव्यवत इति भ्रातृव्यावतः त्रिवृतमिति त्रिवृतम् एव वज्रं संभृत्येति संभृत्य भ्रातृव्याय प्रेति हरति स्तृत्यै अपरिमिताभिरित्यपरिमिताभिः परीति मिनुयात् यं कामयेत अपशुः स्यात् इति अपरिमित्येत्यपरिमित्या तस्य शर्कराः सिकताः वीति ऊहेत् अपरिगृहीत इत्यपरिगृहीत एव अस्य विशूचीनं रेतः परेति सिञ्चति अपशुः एव भवति यं कामयेत पशुमानिति पशुमान् स्यात् इति परिमित्येति परिमित्या तस्या शर्कराः सिकताः वीति ऊहेत् परिगृहीत इति परिगृहीत एव अस्मै समीचीनं रेतः सिञ्चति पशुमानिति पशुमान् एव भवति सौम्या वीति ऊहति सोमः वै रेतोधा इति रेतः धाः रेतः एव तत् दधाति गायत्र्या ब्राह्मणस्य गायत्रः हि ब्राह्मणः त्रिष्टुभः राजन्यस्य त्रैष्टुभः हि राजन्यः शं बार्हस्पत्यं मेधः न उपेति अनमत् सः अग्निं प्रेति अविशत् सः अग्ने कृष्णः रूपं कृत्वा उदिति आयत सः अश्वं प्रेति अविशत् सः अश्वस्य अवान्तरशफ इत्यवान्तरशफः अभवत् यत् अश्वम् आक्रमयतीत्या आक्रमयति यः एव मेधः अश्वं प्रेति अविशत् तम् एव अवेति रुन्धे प्रजापतिनेति प्रजापतिना अग्निः चेतव्यः इति आहुः प्राजापत्य इति प्राजापत्यः अश्वः यत् अश्वम् आक्रमयतीत्या आक्रमयति प्रजापतिनेति प्रजापतिना एव अग्निं चिनुते पुष्करपर्णमिति पुष्करपर्णम् उपेति दधाति योनिः वै अग्नेः पुष्करपर्णमिति पुष्करपर्णं स योनिमिति सा योनिम् एव अग्निं चिनुते अपां पृष्ठम् असि इति उपेति दधाति अपां वै एतत् पर्णमिति पुष्करपर्णं रूपेण एव एनत् उपेति दधाति ब्रह्मजज्ञानम् इति रुक्तम् उपेति दधाति ब्रह्ममुख इति ब्रह्ममुखाः वै प्रजापतिरिति प्रजापतिः प्रजा इति प्राजाः असृजत ब्रह्ममुख इति ब्रह्ममुखाः एव तत् प्रजा इति प्राजाः यजमानः सृजते ब्रह्मजज्ञानम् इति आह तस्मात् ब्राह्मणः मुख्यः भवति यः एवं वेद ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति न पृथिव्यां न अन्तरिक्षे न दिवि अग्निः चेतव्यः इति यत् पृथिव्यां छिन्वीता पृथिवीं शुचा अर्पयेत् न ओषधयः न वनस्पतयः प्रेति जायेरन् यत् अन्तरिक्षे छिन्वीता अन्तरिक्षं शुचा अर्पयेत् न वयागंसि प्रेति जायेरन् यत् दिवि छिन्वीता दिवं शुचा अर्पयेत् न पर्जन्यः वर्षेत् रुक्मम् उपेति दधाति अमृतं वै हिरण्यम् अमृते एव अग्निं छिनुते प्रजात्या इति प्राजात्यै हिरण्मयं पुरुषम् उपेति दधाति यजमानलोकस्येति यजमानलोकस्य विधृत्या इति विधृत्यै यत् इष्टकायाः तृण्णमित्या तृण्णम् अनुपदध्यादित्यनो उपदध्यात् पशूनां च यजमानस्य इति
अन्नम् अपीति दध्यात् दक्षिणतः प्राञ्छम् उपेति दधाति दाधार यजमानमिति यजमान लोकम् न पशूनां च यजमानस्य च प्राणमिति प्राणम् अपीति दधाति अथो इति खलु इष्टकायाः आतृण्णमित्या तृण्णम् अनु उपेति दधाति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत सृष्ट्यै ईद्रप्सः च स्कन्दा इति अभीति मृशति होत्रासु एव एनाम् प्रतीति स्थापयति होत्रासु एव एनम् प्रतीति स्थापयति सृचौ उपेति दधाति आज्यस्य पूर्णां कार्ष्मर्यमयीमिति कार्ष्मर्यमयीं दध्नः पूर्णाम् औदुम्बरीम् इयं वै कार्ष्मर्यमयीति कार्ष्मर्यमयी असौ औदुम्बरी इमे इति एव उपेति धत्ते तूष्णीम् उपेति दधाति नाहि इमे इति यजुषा आप्तुम् अर्हति दक्षिणाम् कार्ष्मर्यमयीमिति कार्ष्मर्यमयीम् उत्तरामित्युत्तराम् औदुम्बरीम् तस्मात् अस्याः असौ उत्तरेत्युत्तरा आज्यस्य पूर्णां कार्ष्मर्यमयीमिति कार्ष्मर्यमयीं वज्रः वै आज्यम् वज्रः कार्ष्मर्यः वज्रेण एव यज्ञस्य दक्षिणतः रक्षागुंसि अपेति हन्ति दध्नः पूर्णाम् औदुम्बरीं पशवः वै दधि ऊर्क उदुम्बरः पशुषु एव ऊर्जं दधाति पूर्णे इति उपेति दधाति पूर्णे इति एव एनम् अमुष्मिन् लोके उपेति तिष्ठेते इति विराजीति विराजी अग्निः चेतव्यः इति आहुः सृक् वै विराडिति विराट् यत् सृचौ उपधातीत्युपाति विराजीति विराजी एव अग्निं छिनुते यज्ञमुखे यज्ञमुख इति यज्ञमुखे यज्ञमुखे वै क्रियमाणे यज्ञं रक्षागुंसि जिघागुंसन्ति यज्ञमुखमिति यज्ञमुखं वै रुक्मः यत् रुक्मः आघारयति यज्ञमुखादिति यज्ञमुखात् एव रक्षागुंसि अपेति हन्ति पञ्चभिः व्याघारयतीति वि आघारयति पाङ्क्तः यज्ञः यावान् एव यज्ञः तस्मात् रक्षागुंसि अपेति हन्ति अक्ष्णया व्याघारयतीति वि आघारयति तस्मात् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिस्थित्यै स्वयमातृण्णामिति स्वयम् आतृण्णाम् उपेति दधाति इयं वै स्वयमातृण्णेति स्वयम् आतृण्णा इमाम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव अस्यां दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निं छिनुते प्रथमा इष्टका उपधीयमानेत्युपधीयमाना पशूनां च यजमानस्य च प्राणमिति प्राणम् अपीति दधाति स्वयमातृण्णेति स्वयम् आतृण्णा भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत सृष्ट्यै अथो इति सुवर्गस्येति सुभागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै अग्नौ अग्निः चेतव्यः इति आहुः एषः वै अग्निः वैश्वानरः यत् ब्राह्मणः तस्मै प्रथमाम् इष्टकाम् यजुष्कृतामिति यजुः कृतां प्रेति यच्छेत् तां ब्राह्मणः च उपेति दध्याताम् अग्नौ एव तत् अग्निं छिनुते ईश्वरः वै एषः आर्तिम् आर्तोरित्या अर्थोः यः अविद्वान् इष्टकाम् उपदधातीत्युपदधाति त्रीन् वरान् दद्यात् त्रयः वै प्राणा इति प्राणाः प्राणानामिति प्राणानाम् स्मृत्यै द्वौ एव देयौ द्वौ हि प्राणाविति प्राणौ एकः एव देयः एकः हि प्राण इति प्राणः पशुः
वै एषः यत् अग्निः न खलु वै पशवः आयवसे रमन्ते दूर्वेष्टकामिति दूर्वा इष्टकाम् उपेति दधाति पशूनां धृत्यै द्वाभ्याम् प्रतिष्ठित्या इति प्रतिस्थित्यै काण्ड अत्काण्डादिति काण्डात् काण्डात् प्ररोहन्तीति प्ररोहन्ति इति आह काण्डेन काण्डेनेति काण्डेन काण्डेन हि एषा प्रतिष्ठतीति प्रतिष्ठति एव नः दूर्वे प्रेति तनु सहस्रेण शतेन च इति आह सहस्रः प्रजापतिरिति प्रजापतिः प्रजापतेरिति प्रजापतेः आप्त्यै देवलक्ष्ममिति देवलक्ष्मं वै त्र्यालिखितेति त्रिआलिखिता लक्ष्मानमित्युत्तरा लक्ष्मानं देवाः उपेति अदधत अधरलक्ष्मानमित्यधर लक्ष्मानम् असुराः यं कामयेत वसीयान् स्यात् इति कामयेत वसीयान् स्यात् इति उत्तरलक्ष्मानमित्युत्तरलक्ष्मानं तस्य उपेति दध्यात् वसीयान् एव भवति यं कामयेत पापीयान् स्यात् इति अधरलक्ष्मानमित्यधरलक्ष्मानं तस्य उपेति दध्यात् असुरयोनिमित्यसुरयोनिम् एव एनम् अनुपरेति भावयति पापीयान् भवति त्र्यालिखितेति त्रिआलिखिता भवति इमे वै लोकाः त्र्यालिखितेति त्रिआलिखिता एभ्यः एव लोकेभ्यः भ्रातृव्यम् अन्तः एति अङ्गिरसः सुवर्गमिति सुवहागम् लोकम् तः पुरोडाशः कूर्मः भूत्वा अनुप्रेति असर्पत् यत् कूर्मम् उपदधातीत्युपदधाति यथा क्षेत्रविदिति क्षेत्रवित् अंजसा नयति एवं एव एनं कूर्मः स्वर्गमिति सुवहागं लोकम् अंजसा नयति मेधः वै एषः पशूनां यत् कूर्मः यत् कूर्मम् उपदधातीत्युपदधाति स्वम् एव मेधं पश्यन्तः पशवः उपेति तिष्ठन्ते श्मशानं वै एतत् क्रियते यत् मृतानां पशूनां कीदृशानि उपधीयन्त इत्युपाधीयन्ते यत् जीवन्तं कूर्मम् उपदधातीत्युपदधाति तेन अश्मशानचिदित्यश्मशानचित् वास्तव्यः वै एषः यत् कूर्मः मधुवाताः रतायत इत्यर्थयते इति दध्ना मधुमिष्टेनेति मधुमिष्टेन अभीति अनक्ति स्वदयति एव एनं ग्राम्यं वै एतत् अन्नं यत् दधि आरण्यं मधु यत् दध्ना मधुमिष्टेनेति मधुमिष्टेन अभ्यनक्तीत्यभि अनक्ति उभयस्य अवरुध्य इत्यवरुध्यै महीद्यौः पृथिवी च नः इति आह आभ्याम् एव एनम् उभयतः परीति गृह्णाति प्राञ्चम् उपेति दधाति सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या इति सम् अष्ट्यै पुरस्तात् प्रत्यञ्चम् उपेति दधाति तस्मात् पुरस्तात् प्रत्यञ्चः पशवः मेधम् उपेति तिष्ठन्ते यः वै अपनाभिमित्यपनाभिम् अग्निं छिनुते यजमानस्य नाभिम् अनुप्रेति विशति सः एनम् ईश्वरः हिगुंसितोः उलूखलम् उपेति दधाति एषा वै अग्नेः नाभिः स नाभिमिति स नाभिम् एव अग्निं छिनुते अहिगुंसायै औदुम्बरं भवति ऊर्क् वै उदुम्बरः ऊर्जम् एव अवेति रुन्धे मध्यतः उपेति दधाति मध्यतः एव अस्मै ऊर्जं दधाति तस्मात् मध्यतः ऊर्जा भुञ्जते यत् भवति प्रजापतिनेति प्रजापतिना यज्ञमुखेनेति यज्ञमुखेन सम्मितमिति सम्मितम् अवेति हन्ति अन्नम् एव अकः वैष्णव्या ऋचा उपेति दधाति विष्णुः वै यज्ञः वैष्णवाः वनस्पतयः यज्ञे एव यज्ञं प्रतीति स्थापयति येषां वै एतत् लोकानां ज्योतिः सम्भृतमिति सम्भृतं यत् उखा
यत् उखाम् उपदधातीत्युपादधाति एभ्यः एव लोकेभ्यः ज्योतिः अवेति रुन्धे मध्यतः उपेति दधाति मध्यतः एव अस्मै ज्योतिः दधाति तस्मात् मध्यतः ज्योतिः उपेति आस्महे सिकताभिः पूरयति एतत् वै अग्नेः वैश्वानरस्य रूपं रूपेण एव वैश्वानरम् अवेति रुन्धे यं कामयेत क्षोधुकः स्यात् इति ऊणां तस्य उपेति दध्यात् क्षोधुकः एव भवति यं कामयेत अनुपदस्यदित्यनुपदस्यत् अन्नम् अद्यात् इति पूर्णां तस्य उपेति दध्यात् अनुपदस्यदित्यनुपदस्यत् एव अन्नम् अत्ति सहस्रं वै प्रतीति पुरुषः पशूनां यच्छति सहस्रम् अन्ये पशवः मध्ये पुरुषशीर्षमिति पुरुषशीर्षम् उपेति दधाति सवीर्यत्वायेति सवीर्यात्वाय उखाय अपीति दधाति प्रतिष्ठामिति प्रतिष्ठाम् एव एनत् गमयति व्यर्धमिति विरुद्धं वै एतत् प्राणैरिति प्राणैः अमेध्यं यत् पुरुषशीर्षमिति पुरुषशीर्षम् अमृतं खलु वै प्राणा इति प्राणाः अमृतं हिरण्यं प्राणेष्विति प्राणेषु हिरण्यशल्कानिति हिरण्यशल्कान् प्रतीति अस्यति प्रतिष्ठामिति प्रतिष्ठाम् एव एनत् गमयित्वा प्राणैरिति प्राणैः समिति अर्धयति दध्ना मधुमिष्टेनेति मधुमिष्टेन पूरयति मधव्यः असानि इति श्रुतातङ्केनेति श्रुता आतङ्क्येन मेध्यत्वायेति मेध्यात्वाय ग्राम्यम् एतत् अन्नं यत् दधि आरण्यं मधु यत् दध्ना मधुमिश्रेणेति मधुमिश्रेण पूरयति उभयस्य अवरुद्ध्य इत्यवरुद्ध्यै पशुशीर्षाणीति पशुशीर्षाणि उपेति दधाति पशवः वै पशुशीर्षाणीति पशुशीर्षाणि पशून् एव अवेति रुन्धे एयं कामयेत अपशुः स्यात् इति विशूचीनानि तस्य उपेति दध्यात् विशूचः एव अस्मात् पशून् दधाति अपशुः एव भवति यं कामयेत पशुमानिति पशुमान् स्यात् इति समीचीनानि तस्य उपेति दध्यात् समीचः एव अस्मै पशून् दधाति पशुमानिति पशुमान् एव भवति पुरस्तात् प्रतीचीनम् अश्वस्य उपेति दधाति पश्चात् प्राचीनं वृषभस्य अपशवः वै अन्ये गो अश्वेभ्य इति गो अश्वेभ्यः पशवः गो अश्वानिति गो अश्वान् एव अस्मै समीचः दधाति एतावन्तः वै पशवः द्विपाद इति द्विपादः च चतुष्पाद इति चतुः पादः च तान् वै एतत् अग्नौ प्रेति दधाति यत् पशुशीर्षाणीति पशुशीर्षाणि उपदधातीत्युपदधाति अमुम् आरण्यम् अन्विति ते दिशामि इति आह ग्राम्येभ्यः एव पशुभ्य इति पशुभ्यः आरण्यान् पशून् शुचम् अनु उदिति सृजति तस्मात् समावत् पशूनां प्रजायमानानामिति प्रजायमानानाम् आरण्याः पशवः कनीयागुंसः शुचा हि हृताः सर्पशीर्षमिति सर्पशीर्षम् उपेति दधाति या एव सर्पे त्विषिहिताम् एव अवेति रुन्धे यत् समीचीनं पशुशीर्षैरिति पशुशीर्षैः उपदध्यादित्युपदध्यात् ग्राम्यान् पशून् दगंशुकाः स्युः यत् विशूचीनम् आरण्यान् यजुः एव वदेत् अवेति तां त्विषिं रुन्धे या सर्पे न ग्राम्यान् पशून् हिनस्ति न आरण्यान् अथो इति खलु उपधेयमित्युपधेयम् एव यत् उपदधातीत्युपदधाति तेन तां त्विषिम् अवेति रुन्धे या सर्पे यत् यजुः वदति तेन शान्तम् पशुः वै एषः यत् अग्निः योनिः खलु वै एषा पशोः वीति क्रियते यत् प्राचीनम् ऐष्टकात् यजुः क्रियते रेतः अपस्या आह उपेति दधाति
योनौ उ एव रेतः दधाति पञ्च उपेति दधाति पाङ्क्ता आह पशवः पशून् एव अस्मै प्रेति जनयति पञ्च दक्षिणतः वज्रः वै अपस्या आह वज्रेण एव यज्ञस्य दक्षिणतः रक्षागुंसि अपेति हन्ति पञ्च पश्चात् प्राचीः उपेति दधाति पश्चात् प्राचीनं रेतः धीयते पश्चात् एव अस्मै प्राचीनं रेतः दधाति पञ्च पुरस्तात् प्रतीचीः उपेति दधाति पञ्च पश्चात् प्राचीः तस्मात् प्राचीनं रेतः धीयते प्रतीचीः प्रजा इति प्राजाः जायन्ते पञ्च उत्तरत इत्युत्तरतः छन्दस्या आह पशवः वै छन्दस्या आह पशून् एव प्रजातानिति प्राजातान् स्वम् आयतनमित्या आयतनम् अभिपरीति ऊहते इयं वै अग्नेः अतिदाहादित्यतिदाहात् अबिभेत् सा एताः अपस्या आह अपश्यत् ताः उपेति अधत्ता ततः वै इमां न अतीति अदहत् यत् अपस्या आह उपदधातीत्युपादधाति अस्याः अनतिदाहायेत्यनति दाहाय उवाचाः इयम् अदत् इत सः ब्रह्मणा अन्नम् यस्या एताः उपधीयान्त इत्युपधीयान्तै यः ऊच एनाः एवं वेदत् इति प्राणभृत इति प्राणभृतः उपेति दधाति रेतसि एव प्राणानिति प्राणान् दधाति तस्मात् वदन् प्राणन्निति प्राणन् पश्यन् शृण्वन् पशुः जायते अयं पुरः भुवः इति पुरस्तात् उपेति दधाति प्राणमिति प्राणम् एव एताभिः दाधार अयं दक्षिणा विश्वकर्मेति विश्वकर्मा इति दक्षिणतः मनः एव एताभिः दाधार अयं पश्चात् विश्वव्यच इति विश्वव्यचः इति पश्चात् चक्षुः एव एताभिः दाधार इदम् उत्तरादित्युत्तरात् सुवः इति उत्तरत इत्युत्तरतः श्रोत्रम् एव एताभिः दाधार इयम् उपरि पतिः इति उपरिष्टात् वाचम् एव एताभिः दाधार दश दशेति दश दश उपेति दधाति सवीर्यत्वायेति सवीर्यत्वाय अक्ष्णया उपेति दधाति तस्मात् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिस्थित्यै याः प्राचीः ताभिः वसिष्ठः आर्ध्नोत् याः दक्षिणा ताभिः भरद्वाजः याः प्रतीचीः ताभिः विश्वामित्र इति विश्वामित्रः याः उदीचीः ताभिः जमदग्निः याः ऊर्ध्वाः ताभिः विश्वकर्मेति विश्वकर्मा यः एवम् एतासां ऋद्धिं वेद ऋध्नोति एव यः आसाम् एवं बन्धुतां वेद बन्धुमानिति बन्धुमान् भवति यः आसाम् एवं क्लिप्तिं वेद कल्पते अस्मै यः आसाम् एवम् आयतनमित्या आयतनं वेद आयतनवानित्यायतनवान् भवति यः आसाम् एवं प्रतिष्ठामिति प्रतिष्ठां वेद प्रतीति एव तिष्ठति प्राणभृत इति प्राणभृतः उपधायेत्युपधाय संयत इति संयतः उपेति दधाति प्राणानिति प्राणान् एव अस्मिन् धित्वा संयद्भिरिति संयतभिः समिति यच्छति तत् संयतामिति संयतान् संयत्वमिति संयत् त्वम् अथो इति प्राण इति प्राणे एव अपानमित्यपानं दधाति तस्मात् प्राणापानाविति प्राणा अपानौ समिति चरतः विशूचीः उपेति दधाति तस्मात् विश्वञ्चौ प्राणापानाविति प्राण अपानौ यत् वै अग्नेः असंयतमित्यसंयतम् असुवर्ग्यमित्यसुवहाग्यम् अस्या तत् सुवर्ग्य इति सुवहाग्यः अग्निः यत् संयत इति संयतः उपदधातीत्युपादधाति समिति एव एनम्
यच्छति सुवर्ग्यमिति सुभाग्यम् एव अकः त्र्यविदिति त्रि अविहीवयः कृतम् अयानाम् इति आह वयोभिरिति वयः भिः एव अयान् अवेति रुन्धे अयैः वयागुंसि सर्वतः वायुमतीरिति वायुमतीः भवन्ति तस्मात् अयम् सर्वतः पवते गायत्री त्रिष्टुप् जगति अनुष्टुगित्यनुष्टुक् पङ्क्त्या सह बृहति उष्णिहा ककुत् सूचीभिः शिम्यन्तु त्वा द्विपदेति द्विपदा या चतुष्पदेति शं उ तनुवे भुवत् ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपद्गस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
इत्युत्सन्न यज्ञ इत्युत्सन्न यज्ञः वै एषः यत् अग्निः किं वा अह एतस्य क्रियते किं वा न यत् वै यज्ञस्य क्रियमाणस्य अन्तर्यन्तीत्यन्तः यन्ति पूयति वै अस्या तत् वेति दधाति अश्विनौ वै देवानां भिषजौ ताभ्याम् एव अस्मै भेषजं करोति पञ्च उपेति दधाति पान्तः यज्ञः यावान् एव यज्ञः तस्मै भेषजं करोति ऋतव्याः उपेति दधाति ऋतूनां क्लृप्त्यै पञ्च उपेति दधाति पञ्च वै ऋतवः यावन्तः एव ऋतवः तान् कल्पयति समानप्रभृतय इति समाना प्रभृतयः भवन्ति समानोदर्का इति समाना उदर्काः तस्मात् समानाः ऋतवः एकेन पदेन व्यावर्तन्त इति वि आवर्तन्ते तस्मात् ऋतवः व्यावर्तन्त इति वि आवर्तन्ते प्राणभृत इति प्राणाभृतः उपेति दधाति ऋतुषु एव प्राणानिति प्राणान् दधाति तस्मात् समानाः सन्ता ऋतवः न जीर्यन्ति अथो इति प्रेति जनयति एव एनान् एषः वै वायुः यत् प्राण इति प्राणः यत् ऋतव्याः उपधायेत्युपाधाय प्राणभृत इति प्राणभृतः उपदधातीत्युपदधाति ॐ ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగల్యలీల సొంపగు జవరాలు మాంగల్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ
పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు